भद्रं पश्येमाक्षवीर्यजत्राः स्थिरैरङ्गैस्तुष्टवागुंसस्तनोभिः यसेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नापोषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम लंग नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हितं वच्मि सत्यं वच्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मवोर्भुवस्वरो गणादें पूर्वमुच्चार्य वर्णादें तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारसान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं वासमङ्कुशधारिणं रथं च वरदानुमस्तैर्बिभ्राणं मोसकध्वजं रक्तं लम्बोदरं सोर्पकर्णकं रक्तवाससं रक्तगन्धानिलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमुच्यतम् आविर्भूतं च शिष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो भ्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते अस्तु लम्बोदरा यैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीपदतमोऽर्तये नमः एतदर्वश्रीसंयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमदीयानो दिवसकृतं पापं नाशयते प्रातरदीयानो रात्रिकृतं पापं नाशयते सायं प्रातः प्रयुञ्जानो पापो भवति धर्मार्थकाममोक्षं च विन्दति इदमधर्मशीर्षमशिष्याय न देयं यो यदि महादासिते स पापीयान् भवति सहस्रावर्तनाध्यम्यं काममधीते तं दमनेन साधयेत् अनेन गणपतिमपि सिञ्चते स वाग्मी भवति चतुर्थ्या मनस्नं जपते स विद्यावान् भवति इत्याधर्वणवाक्यं ब्रह्माद्यावरणं विद्यां न विवेति कदाचनेति यो